सन्न्यासी समाजस्य करुणया जीवति। सन्न्यासिनः स्वकीयः आयः नास्ति। भिक्षया निवासेन च भक्तजनानां संरक्षणेन जीवति। जनाः समर्पयन्ति यथा सन्न्यासी धर्माय जीवनं समर्पयेत्। सन्न्यासिनः मुख्यं कर्म धर्मस्य नायकेन भवति। सर्वप्राणिनां कृपायाः प्रकाशः भवति। न केवलं मनुष्याणां, दुःखिताः अपि पशवः तस्याः कृपायाः क्षेत्रे सन्ति। यदि ब्राह्म्येभ्यः पशुभ्यः कृपा नास्ति तर्हि सन्न्यासी पथभ्रष्टः भवति। यो सन्न्यासी क्षुधितान् वर्षायुक्तान् लघुच्छायायां स्थितान् पशून् अवगच्छति सः पुनः घोषयति, प्रेरयति वा निष्कासयति वा क्षुधितस्वरे अवहेलां करोति, सः न सच्चः सन्न्यासी भवति। सन्न्यासवस्त्रं धर्मस्य प्रमाणं न भवति। केचन सन्न्यासिनः सुखाय केवलं वसनं धरन्ति, न तु परार्थमात्मनः त्यागाय। एवमाचरणं कृच्छ्रशमाय वसनस्य उपयोगः, न तु धर्मस्य अनुष्ठानाय। अनाथान् पशूनां निष्कासनं सा करुणायाः द्वारस्य वन्दना भवति च चित्ते गम्भीरं कर्म सञ्चिनोति। मरणानन्तरं तादृशेषु विपन्नेषु लोकेषु जायते येन यथा पशवः पूर्वं निष्कासिताः। नवजीवनं क्लेशपूर्णं भवति। पूर्वं तिरस्कृताः पशवः आत्मनः प्रतिबिम्बत्वेन पुनर्जायन्ते। नवप्राणिनः विचिन्त्यं जीवनं यान्ति अनाथाः क्षुधिताः च करुणावर्जिताः यथा ते अपरेषु कृतवन्तः। अकृपायाः कर्म चिरकालं सञ्चितम्। एतत् कर्म मरणात् परं न नश्यति। सः कर्मसमुच्चयः जन्मजन्मानि गच्छति। यदि न परिष्क्रियते तर्हि अतिगुरु भवति च दीर्घकालपर्यन्तं तिष्ठति, तदपि अनेकजन्मानि प्रत्यर्पणीयम्।